आसमन्त्रस्य पृथ्वी शक्ति अनन्तवीर्यस्य क्रमदेवता ओम विघ्नश्च चारुं मुद्रामहं नमः शिवाय नमः शिवाय नमः शिवाय। ओम तत्पुरुषाय विद्महे महादेवाय धीमहि तन्न रुद्रः प्रचोदयात्। तत्पुरुषाय विद्महे महादेवाय धीमहि तन्न रुद्रः प्रचोदयात्। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। ओम त्र्यंबक जयामहे सुगंधि पुष्टिवर्धन उर्वारुकमिव बन्धनात् मृत्युर्मुक्षीयमामृतातं नमः शिवाय। ओम सद्यजात प्रपद्यामि सद्यजात वै नमः भवे भवे नाति भवे मम स्वभवाय नमः वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः कालाय नमः बलविक्रमाय नमः बलविक्रमाय नमः बलाय नमः बलप्रमथाय नमः सर्वभूत दमनाय नमः मनन्नमनाय नमः भरेभ्य नमः तवरेभ्य नमः भरेभ्य नमः गुरुचरभ्य नमः नमस्तस्तु रुद्ररूपेभ्य नमः शिवाय। प्रभु श्री श्री वराल बालमुखी देव कर्म कर्मदायक हे महाप्रभु जगतर कल्याण महाप्रभु भक्तमान प्रमाण विश्व पूर्ण कर प्रभु एकोजिनी पूजाधारी ମାନଙ୍କୁ କଲ୍ୟାଣ କରି ମହାପ୍ରଭୁ ତାଙ୍କର ମନସ୍କାମନା ପୂର୍ଣ୍ଣ ପ୍ରଭୁ ନମଃ ଶିବାୟ। ନାଗସ୍ୱମିତ୍ର ଶ୍ରୀମାନ ଦାସ ଦାସ ସପରିବାର କଲ୍ୟାଣ କରି ସମସ୍ତ ପ୍ରଦାନ କରି ପ୍ରଭୁ ବିଘ୍ନ ଶୀଘ୍ର ସପରିବାର କଲ୍ୟାଣ ରଖି ମହାପ୍ରଭୁ ବାବା हे देवादिदेव प्रभु आशुतोष प्रभु श्री श्री वराह बालुकेश्वर देव नमः शिवाय। ओम नमः शिवाय।